दशकं 32। पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽध्यदकाण्डकल्पे निद्रोन्मुखब्रह्ममुखादृतेषु वेदेष्वदित्सखिलमत्स्यरूपम् सत्यव्रतस्य द्रविलुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्वम् अदृश्यताः कश्चन बालमीनः क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरच्चानशिषे विभो त्वं योगप्रभावाद् भवदाज्ञयैव नीतस्ततत्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्तेगनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिणि उद्घूर्णमानः शरणं ययौ त्वां धरां त्वदादेशकरीमवाता नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् झषाकृतिं योजनलक्षदीर्घां ददानमुच्चैस्तरतेजसं त्वां निरीक्ष्य तुष्टा मुनयस्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणि बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संसूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपं तं वैवस्वताख्यमनुमादधानः क्रोधाधयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसं तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः। श्रीहरे नमः। नारायण किल गुरो भगवन् नमस्ते।